श्रीपरमात्मने नमः। अथ विष्णुसहस्रनामस्तोत्रम्। अथ ध्यानम्। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। श्रीपरमात्मने नमः। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभासत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तः कं कमरचन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्म उवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सत्तथोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मो अधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नराः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानः पुरुषेश्वरः। नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवस्तारुणभूतादिनिरभ्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः। अनादिनिधनं धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्तुष्टः स्तविरो ध्रुवः। आग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः। प्रभूतस्त्रिककुग्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधरसः कृतज्ञः कृतिरात्मवान्। सुरेशं सरलं शर्म विस्वरेता प्रजाभवः। अः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिरमेयात्मा सर्वयोगविनिःसृता। वसुर्वसुमना सत्यः समात्मा सम्मितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः। अमृतः शाश्वतस्तारुणवरारोहो महातपाः। सर्वगः सर्वविद्भानु विश्वक्षेणो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दृष्टश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुर्रमोघः शुचिरुर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रयो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमान् नेमेयात्मा महादधिक्। महेश्वासो महीभरता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणाशास्ता विश्वसात्मा सुरारिः। गुरुर्गुरुतमो धामः सत्यासत्यपराक्रमः। निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधीः। अग्रणीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अः संवर्तको वह्निरनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वदिग्विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असङ्ख्येयोऽप्रमेयात्मा विशिष्टः सृष्टिकृच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाहि वृषभो विष्णुर्वृषपरवा वृषोधरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः स्पिविष्टा प्रकाशनः। ओजस्तेजो द्युधरः प्रकाशात्मा प्रतापनः। रिद्धः स्पष्टाक्षरो मन्त्राश्चन्द्रांशुर्भास्करद्युतिः। अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः। औषधं जगतः सेतुः सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो नलः। कामः कामकृतकान्तः कामः कामप्रदा प्रभुः। युगादिकृतयुगावर्तो नैकमायो महासनः। अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित्। इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नवुषो वृषः। क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महीधरः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः। अपां निधिरनिष्ठानमप्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्धधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः। अनुकूलः सतावरतः पद्मी पद्मनिवेक्षणः। पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरभृत्। महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः सरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवानमितासनः। उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहा। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः। परर्धिः परमस्पष्टस्तुष्टा पुष्टा शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः। ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्थावरस्थाणुं प्रमाणं बीजमव्ययम्। अर्थो नर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णास्तविष्टो भूधरमयूपो महामखः। नक्षत्रनेर्मि नक्षत्री क्षमा क्षामा समीहनः। यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः। सर्वदर्शी विभुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुगदासुहेत्। मनोहरो जितक्रोधो वीरबाहुर्विदारिणः। स्वापनः स्वावसो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मकुद्धर्मकृद्धर्मी सदसत्क्षरमक्षरम्। अविज्ञाता सहस्रासुर्विधाता कृतलक्षणः। गभस्तिनेमिः सस्वस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपो मृदपः सोमः पुरुजितपुरुषोत्तमः। विनियोजयः सत्यसन्धो दार्साः सत्त्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः। अजो महार्यः स्वाभाव्योजितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः। महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्ध्रकृत्। महावराहो गोविन्दः सुषेणः कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। एतास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः। दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिर्यो निजः। त्रिसामा सामगः साम निर्वाणं भेषजं विशाक्। सन्न्यासकृच्छमः निष्ठा शान्तिः परायणम्। सुबाङ्गः शान्तिदः सृष्टा कुमदा कुवलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ते निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः। श्रीवत्सवक्षाः श्रीवासः श्रीपति श्रीमताम्बरः। श्रीदः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः। स्वच्छः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः। उदीर्णः सर्वतक्चक्षुर्नीसः शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरतः प्रद्युम्नोमितविक्रमः। कालनेमिनिहा वीरः सौरिः सूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवा केशिया हरिः। कामदेवः कामपालः कामी कान्ताकृतागमः। अनिर्देश्य पुर्विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाकर्तुर्महायज्वा महायज्ञो महाहविः। स्तव्यस्तवप्रियस्तोत्रं स्तुतिः स्तोतारणप्रियः। पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्ननामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमना हविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। सूरसेनो यदुश्रेष्ठः सन्निवासा सुयामुनः। भूतावासो वासुदेवः सर्वासुनिलयो नलः। दर्पः दृप्तदो दृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान्। अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः। एको नैकः सवहकः किं यत्तत्पदनुत्तमम्। लोकबन्धुरलोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चान्दनाङ्गदी। धीरः विषमः शून्यो घृतश्चीरश्चलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक्। सुमेधा मेधजो धन्यः सप्तमेधाधराधरः। तेजो वृषो द्युतिधरः सर्वशस्त्रभृतां वरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावरतो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुर्हारिः। शुभाङ्गो लोकसारङ्गस्तस्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्नलाभः सुलोचनः। अर्को वाचसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महाहृदो महागरतो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः परजन्यः पावनोऽनिलः। अमृतासोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। न्यग्रोधोधुम्बरो अश्वश्चारुस्तान्द्रिसूदनः। सहस्रार्ची सप्तजिह्वा सप्तैधाः सप्तवाहनः। अमूर्तिरनघोचिन्तो भयकृतभयनाशनः। अरुणबृहत्कृष्टास्थूलो गुणभिर्निर्गुणो महान्। अधृतः स्वाधृतः स्वास्य प्रागवंशो वंशवर्धनः। भारभृत्कथितो योगी योगी सह सर्वकामदः। आश्रमः श्रमणः क्षामा सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजिता सर्वसहो नियन्ता नियमो यमः। सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायः प्रिहार्योर्हा प्रियकृतप्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः। रविरविरोचनः सूर्यः सविता रविरोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्डा सदा मरसि लोकाधिष्ठानमद्भुतः। सनातनतमः कपिलः कपिरप्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। रौद्रः कुण्डली चक्री विक्रमीर्जितशासनः। सप्तातिगा सप्तसः शिशिरः सर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणाक्षमिणां वरः। विद्वत्तमो वीतिभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः। चतुरस्त्रो गभीरात्मा विदुषो व्यादुषो दिशा। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननो जन्म जन्मादिर्भीमो भीमपराक्रमः। अधारनिलयो धाता पुष्पः सा प्रजागरः। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवापणः। प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः। भूर्भुवः स्वस्तुरस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृद्यज्ञकृति यज्ञी यज्ञभुग्यज्ञसाधनः। यज्ञान्तकृति यज्ञगुह्य मन्नमन्नाद एव च। आत्मयोनिः स्वयं जातो वैखानः सामगायनः। देवकीनन्दना सृष्टा क्षितिसः पापनाशनः। शङ्खभिन्नन्दकी चक्री सारङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वाप्रहरणायुधः। सर्वाप्रहरणायुधः। इतीदं कीर्तनीयस्य केशवस्य महात्मनः। नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम्। या इदं शृण्वान् नित्यं यश्चापि परिकीर्तयेत्। नाशुभं प्राप्नुयात् किञ्चित् स्वमुत्रेह च मानवः। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्ध्यः स्याच्छूद्रः सुखमाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थवाप्नुयात्। कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम्। भक्तिमान् यः सदोत्थाय शुचिस्तद् गतमानसः। सहस्रं वासुदेवस्य नाम्नां मे तत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च। अचलां श्रियमाप्नोति यः प्राप्नोत्यमुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्येत रोगात् बन्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः। दुर्यातीतरस्यासु पुरुषः पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेवभक्तानामशुभं विद्यते क्वचित्। जन्म मृत्युजराव्याधिभयं नैवोपजायते। इमं स्तमनधीयानः श्रद्धाभक्तिसमन्वितः। युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिर्कीर्तिभिः। न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः। भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। द्यौः सा चन्द्रार्कनक्षत्राः खं दिशो भूर्महोदधिः। वासुदेवस्य वीर्येण विधृतानि महात्मनः। ससुरासुरगन्धर्वः सयक्षो रगराक्षसम्। जगद्वशे वर्तेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः। वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानामाचारः प्रथमं परिकल्पते। आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः। जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तथा साख्यं विद्याः शिल्पादिकर्म च। वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्येकशः। त्रीन् लोकान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्ययः। इमं स्तवं भगवतो विष्णोर्व्यासेन परिकीर्तितम्। पठेद्या इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम्। भजन्ति ये पुष्कराक्षं नाते यान्ति पराभवम्। ॐ तत्सद् इति श्रीमहाभारते शतसाहस्र्यां संहितायां वैस्तक्यामानुशासनि पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रं सम्पूर्णम्।